संस्कृताय नमो नमः। अहम रेणु झा, अंशकालिक सहायक प्राचार्य, नागार्जुन उमेश संस्कृत महाविद्यालयः। अहं तत्रैव साहित्यविषये शिक्षकोऽस्मि। अद्य शास्त्री प्रथमखण्डस्य छात्रान् शीर्षकः काव्यस्योपदेतां युक्त्या समर्थ्य यदि सन्ति प्रमाणानि तर्हि तान्यपि दर्शनीयानि। शीर्षकः काव्यस्योपदेता युक्त्या समर्थ्य यदि सन्ति प्रमाणानि तर्हि तान्यपि दर्शनीयानि। यथा उत्तरम की ओर अहम गमिष्यामि, जाऊंगी। यथा दुःख जिहासैव प्रवृत्तिः प्रतिहेतुः दुःखनाशश्च मोक्षसंभवः मोक्षश्च मोक्षप्रयोगी वाक्य जन्य ज्ञानेनेति परंपराया काव्यं मोक्षोपयोगी वाक्ये व्युत्पत्त्या धायकमिति कस्याध्ययनमावश्यकम्। अतः एवोक्तं ग्रन्थकृता। धर्मार्थकाममोक्षेषु वैचक्षण्यं कलासु च करोति कीर्तिं प्रीतिं च साधुकाव्यनिषेवणम् इति। यथा कहने का भाव है कि एक शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके च कामधुग् भवतीति च श्रुतिः। सम्यक् ज्ञातस्य शब्दस्य श्रीनारायण चरणारविन्दस्तवादिना सुप्रयोगात् धर्म प्राप्तिः सिद्धैव। यथा सूर्यशतकेन आदित्यं प्रसाद्य मयूरस्य कुष्ठनिवृत्तिः इति। यदा अर्थप्राप्तिस्तु हर्षादिभ्यः धावकादिकवीनां प्रसिद्धैव। कामप्राप्तिस्तु अर्थद्वारैवेति विदित में तत्। यद मोक्षप्राप्तिस्तु मोक्षोपयोगी वाक्ये व्युत्पत्त्याय धायकत्वात् सुप्रतीतैव उपादेयतां प्रमाणञ्च। यथा काव्यालापाश्रये केचिद् गीतकान्यलिखानि च काव्यालापाश्रये केचिद् गीतकान्यखिलानि च शब्दमूर्तिधरस्यैते विष्णोरंसा महात्मनः नरत्वं दुर्लभं लोके विद्या तत्र सुदुर्लभा कवित्वं दुर्लभं तत्र शक्तिस्तत्र सुदुर्लभा। नमो नमः।